महोदय आगच्छतु महोदय बहु कार्याणि सन्ति महोदय अनन्तरम् गच्छामि महोदय न इदानीम् अल्पाहारसमये अल्पाहारं करोतु आगच्छतु मम पत्नी तु अत्यन्तं शुचितया रुचिपूर्णतया करोति स्वादिष्टं पाकं करोति आगच्छतु किन्तु तस्याः कष्टं किमर्थं सा अत्यन्तं शीघ्रतया करोति आगच्छतु भवान् अद्य अल्पाहारं महोदय आगच्छतु उपविशतु महोदय अयि आगच्छतु अस्माकं मित्रम् आगतवान् रामचन्द्रमहोदय चिन्ता मास्तु मम पत्नी एवं अल्पाहारं सिद्धं कृत्वा आनयति एवं कुर्मः चेत् सा आनयति एवं अयि बुभुक्षा तु अस्ति मम बहु चिन्ता मास्तु सर्वं सम्यक् भवति बहु स्वादिष्टं भवति अयि सिद्धं करोतु महोदय भवान् किं चिन्तयति पिल्ले चिन्तयति वा नास्ति संस्कृत लर्निंग संस्कृत भाषाभ्यास निमित्तं बालानां कृते निर्मितमस्ति पश्यतु अत्यन्तं मृदु अपि भवति सत्यं उपरि पश्यति इदं पिल्लो नास्ति महोदय पश्यतु अन्तः इतोपि विषयाः सन्ति एकवारं पश्यतु संख्याः सन्ति फलानां नामानि पुष्पाणां नामानि एवमेव मासानां नामानि ऋतवः बालाः न जानन्ति किल ऋतवः सत्यं ऋतुनामानि सन्ति वर्णमालां पश्यति चेत् अत्र महापुरुषाणाम् अक्षरशः महापुरुषाणां नामानि सन्ति बहु उत्तमम् अस्ति लघु बालकानां बहु उपयोगाय अस्ति खलु आम् महोदय पश्यतु सत्यम् अहं न दृष्टवान् एव प्रैमरी स्कूल्स् प्ले स्कूल्स् रिटर्न् गिफ्ट्स् बर्त्डे गिफ्ट्स् रूपेण संस्कृतं वयं दातुं शक्नुमः बालानां शिशोः भाषा संस्कृतं महोदय सत्यं बहु उत्तमम् अस्ति महोदय अर्धघण्टा जाता एतावत्पर्यन्तम् भवान् एवं करोति तर्हि आगच्छति इति उक्तवान् आगच्छतु अयि शीघ्रम् आनयतु चिन्ता मास्तु एवं बहुविधम् एवं रक्तवर्णे अपि निर्मितवन्तः नीलवर्णे एवमेव पिङ्क् कलर् वर्णे अपि वयं निर्मितवन्तः भवान् चिन्ता मा करोतु अल्पाहारः एवं बहु रुचिपूर्णतया कृत्वा आनयति आगच्छति तदेव तस्याः चातुर्यमस्ति विशेषः पाककौशलं तदेव अस्ति तस्याः सा किमपि करोति चेत् एवं इन्धनस्य उपयोगिता न भवति सुगन्धः न आयाति तत्र पदार्थानाम् आवश्यकता एव न भवति फलं सा अल्पाहारं करोति अत्यन्तं स्वादु करोति वास्तविकरूपेण खादामः वा केवलं मानसिकरूपेण एव कार्यं भवति वा अत्र वयं तस्याः पाकं वयं खादामः चेत् परं सः सुगन्धः अपि न भवति पश्यतु महोदय अर्धघण्टा जाता घण्टा अपि अभवत् पुनः तर्हि किं कुर्मः वदतु किमपि आर्डर् कुर्मः आर्डर् किं ज़ोमेटो स्विग्गी मध्ये आर्डर् कुर्मः महोदय एवं वा नो चेत् मम प्राणाः गच्छन्ति बहु बुभुक्षा अय्यो अद्यैव मम कृते अल्पाहारः भवति चिन्तितवान् स्विग्गी ज़ोमेटो आर्डर् वा पश्यतु सर्वान् स्वीकरोति एकवारम् अस्तु मित्राय अल्पाहारः देयः एव समयः तु जायते अस्तु परं स्विग्गी ज़ोमेटो इत्यादिकम् आर्डर् कथं करणीयं धनं कथं प्रेषणीयं प्रथमं किं खादामः पूरिकां खादामः मसालादोशां खादामः परं कथं ज़ोमेटो स्विग्गी आर्डर् कथं देयम् अहं न जानामि किल